ओंकार बिंदु संयुक्तं नित्यं ध्यायन्ति योगिनां कामदं मुख्यदं तुभ्यं ओंकाराय नमो नमः। गुरु ब्रह्मा गुरुर्विष्णु गुरुदेव महेश्वर गुरु साक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः। अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्रीगुरवे नमः। अखण्डमण्डलाकारं व्याप्तं येन चराचरं तत्पदं दर्शितं येन तस्मै श्रीगुरवे नमः। ध्यानमूलं गुरोर्मूर्ति पूजामूलं गुरोर्पदम् मंत्रमूलं गुरोर्वाक्यं मोक्षमूलं गुरोर्कृपा। ब्रह्मानन्दं परमसुखदं केवलं ज्ञानमूर्ति द्वन्द्वातीतं गगनसदृशं तत्त्वं अस्यादिलक्ष्यम्। एकं नित्यं विमलमचलं सर्वधी साक्षीभूतं भावातीतं त्रिगुणरहितं सद्गुरुं तं नमामि। मन्नाथ श्री जगन्नाथ मद्गुरु श्री जगद्गुरु मदात्मा सर्वभूतात्मा तस्मै श्री गुरवे नमः। जंगारु ब्रह्ममूर्ति प्रणवतनुधरं सर्ववेदान्तसारं भक्तानां कल्पवृक्ष भवजलतरणि सर्वतत्त्वानुतत्त्वं योगीनां हंसतत्त्वं हरिहरनमितं श्रीपति वैष्णवानां शैवानां भैरवश्च पशुपति परमशक्तितत्त्वं च शाक्तं। बौद्धानां बुद्धसाक्षात् ऋषभजतिवर जैनसिद्धान्तसारं तं देव पातु नित्यं कलिकलुषहरं नीलशैलाजिनाथम्। अथ श्रीमद्भागवत महापुराणं नवमः स्कन्धः विंशोऽध्याय। पुरुंकवंश राजा दुष्यंत और भरतंक चरित। नारायणं नमस्कृत्यं नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। मूकं करोति वाचालं पङ्गुं लङ्घयते गिरिं यत्कृपातमहं वन्दे परमानन्दमाधवं। निगमकल्पतरोर्गलितं फलं सुखमुखातमृतं द्रवसंयुतं पिबतं भागवतं रसमालयं मुहुरहो रसिका भुवि भावुकाः। श्रीशुक उवाच पुरोर्वंशं प्रवक्ष्यामि यत्र जातोऽसि भारत यत्र राजर्षयो वंश्या ब्रह्मवंश्याश्च जगिरे। जनमे जयः भूत्पूर्व प्रचिन्वांस्ततस्ततः प्रवीरोऽथ नमस्वै तस्माच्चारुपदोऽभवत्। तस्य सुद्युरभूत् पुत्र तस्मात् बहुभवस्तव सञ्जातिस्तस्याहं जाति रौद्रास्त सत्सुतः स्मृतः। ऋतये जुस्तस्य कुख्येयु स्थण्डिलेयु कृतेयुक जलेयु सन्ततेयुश्च धर्मसत्यव्रतेयवः। दशैतेऽप्सरः पुत्रा वने जुष्मामवस्मृत घृताच्यां इन्द्रियाणि वो मुख्यस्य जगदात्मनः। ऋतेयोरन्ति घोरभूत् तत्रयस्तस्यात्मजा नृप सुमतिर्ध्रुवो प्रतिरथ कन्नो प्रतिरथात्मजा। तस्य मेधातिथिस्तस्मात् प्रस्कुल्याद्वाजुजातय पुत्रोऽभूत् सुमतेरभ्यो दुष्यन्त तत्सुतो मतः। दुष्यन्तो मृगयां जातः
कन्याश्रमपदं गत तत्रासीनं स्वप्रभया मनयन्तीं रमाय विलोक्य सद्यो मुमुहे देवमायामिव स्त्रियं बभासे तां वरारोहां भटैः कतिपयोर्भृतैः तद्दर्शनं प्रमुदितः सन्निवृत्तपरिश्रमं पप्रच्छ कामसन्तप्तः प्रसञ्जस्मृत्याय गिरा का त्वं कमलपत्राक्षी कस्यासि हृदयङ्गमे किं वा चिकीर्षितं तत्र भवत्या निर्जने वने व्यक्तं राजन्यतनया वेद्यहं त्वां सुमर्जमे न हि चेत् पौरवाणाम् अधर्मे रमते क्वचि शकुन्तलोवाच विश्वामित्रत्मजा वह्यं त्यक्ता मेनकया वने वेदैतत् भगवान् कन्नो वीर किं करभामते आश्यत्यां ह्यरविन्दाख्य गृह्यत्यां मरणं च न भुज्यतां सन्ति निवारा उष्यतां यदि रोचते दुष्यन्त उवाच उपपन्नमिदं शुभ्रूजाताय कुशिकान्वये स्वयं हि वृणते राज्ञां कन्यका सदृशं वरम् ओमित्युक्ते यथा धर्मम् उपजेमे शकुन्तलां गान्धर्व विधिना राजा देशकालविधानवेत् अमोघवीर्यो राजर्षिर्महिष्यां वीर्यमादधे स्वभूते स्वपुरं जातः कालेनासुतशाश्वतं कण्वः कुमारस्य वने चक्रे समुचितः क्रिया बद्ध्वा मृगेन्द्रास्तं सरसा क्रीडति स्म स बालकः तं दुरात्य विक्रान्तम् आदाय प्रमोदोत्तमा हरे हंसासम्भूतं भर्तृन्तीकम् अभागमत् यदा न जगृहे राजा भार्या पुत्रवनिन्दितौ शृण्वतां सर्वभूतानां खेवागा आशरीरिणे माता हस्त्रा पितुः पुत्रो येन जातः स एव स भरस्व पुत्रं दुष्यन्त मावमस्ता शकुन्तलां रेतेधा पुत्रनयति नरदेव जमक्षयात् त्वं चास्य धातागर्भस्य सत्यमाह शकुन्तला पितर्जु परते सोऽपि चक्रवर्ती महायशा महिमा गीयते तस्य हरेरंसः भुवो भुवि चक्रं दक्षिणहस्तस्य पद्मकोशस्य पादयोः ईजे महाभिषेकेण सोऽभिषिक्तो अधिराजविभुः पञ्चपञ्चाशतामेतैर्गङ्गायामनुवाजिभिः मां तेयं पुरोधाय जमुनायामनु प्रभु अष्टसप्ततिमेधास्मान् बबन्ध प्रददत् वसु भरतस्य हि दौष्यन्तेरग्निसाची गुणे चिता सहस्रं बद्धसो यस्मिन् ब्राह्मणागा विभेजिरे त्रयस्त्रिंशत्शतं न्यसान् बद्ध्वा विस्मापयन् नृपान् दोषन्तीत्यगान् मायां देवानां गुरुमाययो मृगान् शुक्लदतः कृष्णान् हिरण्येन परिवृतान् अदात् कर्मणिमस्नारे नियुतानि चतुर्दश भरतस्य महत्कर्म न पूर्वेण पुरे परे नृप नैवार् पुनैर्व प्राप्यन्ति बाहुभ्यां त्रिदिवं यथा किरातहूणान् जवनान् अन्ध्रान् कंकान् खसञ्चकान् अब्रह्मण्यान् नृपांश्चाहन् म्लेच्छान् दिग्विजयोखिलान् जित्वा पुरासुरा देवान् जे रसौ कांसिभेजिरे देवस्त्रियो रसां निहिता प्राणिभिः पुनरहरात् सर्वकामान् दुदुहतु प्रजानां तस्य रोदसी समास्त्रीण वसाहस्मि
दिक्यूचक्रम् अवर्तयत्। स सम्राट् लोकपालाख्यैः ऐश्वर्यम् अधिराट् स्त्रियं चक्रं चास्खलितं प्राणान् दृश्यत्युपररामः। तस्यास्सन्नृपवैदर्भ्य पत्नस्त्रीश सुसमतः जग्मुस्त्वा गभयात् पुत्रान् नानुरूपा इति ऋते। तस्यैवं वितथे वंशे तदर्थं जजत सुतं मरुत्स्तोमेन मरुतो भरद्वाजम् उपाददुः। अन्तर्पत्न्यां भ्रातृपत्न्यां मैथुनाय बृहस्पति प्रवृत्तो वारितो गर्भं सप्त्वा वीर्यम् अवासृजत्। तं त्यक्तुकामां ममतां भर्तृत्यागः विशङ्कितां नाम निर्वचनं तस्य श्लोकमेनं सुराजगुः। मूढे भरद्वाजमिमं भरद्वाजं बृहस्पते जातौ यदुक्त्वा पितरौ भरद्वाजः स्वतः चोद्यमानासुरैरेवं मत्वा वितथमात्मजं व्यसृजन् मरुतो बिभ्रन् दत्तोऽयं वितथेऽन्वये इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां नवमस्कन्धे 20ोऽध्यायः। भीमस्यापि ऋणे भङ्गो मुनेऽपि मतिभ्रमं यदि शुद्धं वशुद्धं वा मम दोष न विद्यते। श्रीकृष्णार्पणमस्तु श्रीकृष्णार्पणमस्तु श्रीकृष्णार्पणमस्तु।